अथ अष्टाविंशोऽध्यायः। मिथुनराशेः पुनर्वसु नक्षत्रस्य प्रथमचरणम्। शिव उवाच ये नरा परद्रव्यं च हरन्ति सततं प्रिये ते नरा दुःखिता यान्ति रोगेनैव प्रपीडिताः। ऋणं यस्य गृहीतं वै तदृणं न ददाति च ऋणसम्बन्धतो देवी पुत्रो भवति दारुणः। तस्य गात्रं च वै भग्नं धातु छिन्नं तथा नरः। कन्याघाता तु पूर्वं हि फलं भवति तादृशम्। अवन्ती पुरतो देवी ख्यातच्चैव सुशोभनम्। क्रोशमात्रं ततो देवी चोतरे नगरं तथा वसन्तपुरमित्याख्यं वसन्ति बहवो जनाः। नाम्ना तन्मध्य आभीरो नन्दनो वसति प्रिये तस्य भार्या तु विख्याता नाम्ना वै सुन्दरी प्रिये। सर्वथा च महादेवी कृपणः सह भार्यया मित्रं तस्य महादेवी ब्राह्मणो वेदपारगः। स तिष्ठति पुरी मध्ये धनं च बहु सञ्चितं प्रत्यहं च पराह्नेन भोजनं कुरुते स तु। यदा वृद्धत्वमायातस्त्वां पुरीं च तदा त्यजत् आगतो मित्रपार्श्वे वै वसन्ते वै पुरे शुभे। आबीरो हि गृहे वासं मित्रत्वात् दत्तवान् स्वयं बहुकालमवासीत् स तत्प्रीत्या सुरसुन्दरी। आभीरेण ततो देवी स्वर्णं दृष्ट्वा प्रहर्षितः तस्य स्वर्णं समाहृत्य स्वगृहे स्थापितं तदा। ब्राह्मणेन महत्कष्टं कृतं द्रव्यस्य शोकतः महाशोकं समायुक्तः काश्यां चैव समागतः। शरीरं चाति तत्याज्य स्वर्णशोकेन वै द्विजः। शूद्रेणैव महादेवी तस्य स्वर्णं प्रभुज्यते। ततो बहुगते काले मरणं तस्य चाभवत्। नरके पातयामास यमदूतैर्यमाज्ञया 6 वर्षसहस्राणि भुक्तवान् नरकयातनां। ततस्तेन तु प्रेतत्वं भुक्तं वर्षसहस्रकम्। उल्लूकत्वं वरारोहे कौशिक्या निकटे ततः सरव्या उत्तरे कूले मानुषत्वं ततो भवत्। मध्यदेशे च भो देवी पत्न्या सह वरानने धनधान्यसमायुक्तो राजसेवासु तत्परः। जातः पुनर्वसौ देवी प्रथमे चरणे खलु पूर्वजन्मनि भो देवी दत्तवान् गोशतं यतः। भूपतित्वं ततो देवी धनाढ्यत्वं भवेत् खलु। ब्राह्मणस्य हृतं स्वर्णं चौरेण यत्पुरा तेन पापेन भो देवी पुत्रस्य मरणं खलु। तस्य शान्तिं प्रवक्ष्यामि तत्सर्वं शृणु पार्वती। गृहवित्ताष्टमं भागं पुण्यकार्यं च कारयेत्। गायत्री जातवेदाभ्यां या फलीति तथा प्रिये। लक्षत्रयं जपं कुर्यात् दशांशं हवनं ततः। तर्पणं मार्जनं चैव दशांशक्रमतस्तथा। हरिवंशस्य श्रवणं चण्डिकार्चनमेव च शिवार्चनं विशेषेण वापिकां चैव कारयेत्। कूपं चैव तडागं च पथि मध्ये च कारयेत्। कूष्माण्डं नारिकेलं च पञ्चरत्नसमन्वितं गङ्गा मध्ये प्रदातव्यं शनौ चाश्वत्थपूजनम्। फलसप्तदशेनैव प्रतिमां कारयेत् बुधः। चतुष्कोणां ततो वेदी रौप्यं 10 फलान्विताम्। तन्मध्ये प्रतिमां स्थाप्य सपुत्रस्य द्विजस्य तु पूजयामास वै भक्त्या मन्त्रेणानेव वै शिवे। श्रीं नमो भगवते वासुदेवाय। श्रीब्रह्मणे नमः। श्री अनन्ताय नमः। श्रीः पुरुषाय नमः। पुरुषोत्तमाय नमः।
श्रीशार्ङ्गिने नमः। श्रीः पीताम्बराय नमः। श्रीश्चक्रपाणये नमः। श्री अच्युताय नमः। श्रीगदाधराय नमः। वासुदेवादिदशभिर्मन्त्रैरेभिः पृथक् पृथक् पूजयेत् प्रतिमां तां तु ततो दद्याद्विजन्मने। पूजयेत् देवदेवेशं सर्वपापापनुत्तये। ततः सम्प्रार्थ्य देवेशं शङ्खचक्रगदाधरं पीताम्बरं चतुर्बाहुं पुण्डरीकनिभेक्षणं वासुदेव जगन्नाथं धराधर गुरो हरे। मम पूर्वकृतं पापं क्षम्यतां परमेश्वर। ततो गां कपिलां दद्यात् स्वर्णशृङ्गी सुनूपुरां। विधिवद्वेदविदुषे ब्राह्मणाय तपस्विने दशवर्णां ततो दद्यात् ब्राह्मणान् भोजयेत् ततः। भूमिदानं ततो दद्यात् विप्राय विदुषे ततः। एवं कृतेन सन्देहः पूर्वपापं विनश्यति। सन्तानो जायते देवी रोगाणां संक्षयस्ततः। कन्यका नैव जायन्ते वन्द्यात्वं च प्रणश्यति इति 28 अध्यायः।